कृष्णाय गोविंद। तृतीयः अध्यायः। एवमेतन्निगदितं दृष्टवान् यत् भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणाम् इत्येतदुक्त्वा अनन्तरं बहुक्तं तृतीयाध्याये द्वितीयस्कन्धे तृतीयाध्याये एतत् सर्वमुक्तम्। आयुर्हरति वै पुंसाम् उद्यन्नस्तञ्च यन्नसौ तस्यर्थे यक्षणो नीतः उत्तमश्लोकवार्तया। वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युः हि समागमे। तृतीय अध्याये कति श्लोकाः? यज्ञं यजेत् यशस्कामः पोषकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां स्मृसतीं धर्मार्थं उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निरृतीन् तु अभिचरन् यजेत् ग्रामकामः यजेत् सोमम् अकामः पुरुषं पुमान् अकामः सर्वकामो वा मोक्षकामश्च उदारधीः मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम्। एतत् सर्वमुक्तम्। एतावानेव यजतां यः निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतसङ्गतः। एवञ्च अन्यदेवतायाजिनाम् अपि अन्यदेवतां ये उपासनां कुर्वन्ति तेषां कृते त्रैविद्याः इति नाम दत्तं भगवद्गीतायाम्। एवञ्च अन्यदेवान् उपास्य यदि फलं स्वीकुर्वन्ति ते पुरुषाः त्रैविद्याः इति श्रीमद्भगवद्गीतायाम् उक्तं। तदेव अत्रापि उच्यते। अन्यदेवतायाजिनाम् अपि त्रैविद्यानां तेषां मोक्षः आवश्यको वा न वा? आवश्यकः। तैरपि मोक्षः अपेक्षितो वर्तते। एवञ्च मोक्षार्थं किं करणीयं? तैरपि भागवतसङ्गत्या तत्त्यागेन परमपुरुषं यजतां मोक्षः भवति इति अत्र उच्यते। अर्थात् श्रीमद्भागवतस्य श्रवणादिकं तैः अवश्यम् अनुष्ठेयम्। अनन्तरं पूर्वं यदुक्तम् अन्यान् देवान् ये यजन्ति तत्सर्वं विहाय केवलं श्रीकृष्णस्य विषये ज्ञानं भक्तिं च सम्पाद्य यदि प्रवर्तयन्ति तर्हि तेषां मोक्षः अवश्यं भविता इत्येव उच्यते। अतः परमपुरुषं श्रीहरिं श्रीकृष्णं यजतां मोक्षो भवति इति इदानीम् अत्र उच्यते। एतावनेव यजतां यः निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतसङ्गतः। इह अर्थात् कर्मभूमौ यजतां नानाविधयागं कुर्वतां त्रैविद्यानां पुनः भागवतसङ्गतः अर्थात् भगवद्भक्तेन कथिता या हरिकथा वर्तते तस्याः हरिकथायाः सङ्गः सम्पर्कः समागमः भवेत्। एवञ्च तादृशभागवतकथा सङ्गात् किं भवति? भगवती अचलः भावः जागर्ति अर्थात् अचलः भक्तिभावः समुदेति। यद् एतावानेव निःश्रेयसस्य अर्थात् मोक्षस्य परमपुरुषार्थस्य मोक्षस्य
आवृत्ति पुनरावृत्ति रहितस्य मोक्षस्य उदयः लाभः तदेव लाभः अस्माकं जीवने वर्तते अन्यत् सर्वं तुच्छम् यद्यत् पूर्वमुक्तं तत्सर्वं तुच्छं भवति निश्चय तत्र उक्तं किं पशुकामः धनकामः राज्यकामः ग्रामकामः इत्यादिकं सर्वमपि उक्तं तत्सर्वं तुच्छं तत् न अपेक्षितव्यं केवलं मोक्षः अपेक्षणीयः तदर्थं किं करणीयं भक्तिरावश्यकी सा भक्तिः कथम् उदेति भागवतानां समागमात् ये भगवद्भक्ताः भागवतकथायां निरताः ये वर्तन्ते भागवतकथां ये जानन्ति ये कथयन्ति तत्समीपं गत्वा श्रुत्वा श्रुत्वा पुनः मननं विधाय अचलः भक्तिभावः सम्पादनीयः तेन भक्तिभावेन अस्माकं परमपुरुषार्थः भविष्यति अन्यत् सर्वं वर्तते किल लोके इति चेत् तत्सर्वं त्याज्यम् कुतः त्याज्यं तत्तुच्छम् अद्य आगमिष्यति पुनः किञ्चित् कालं स्थित्वा पुनः तद्गमिष्यति यदि मोक्षः उपलभ्यते तर्हि कदापि अयं मोक्षः नैव गच्छति अतः मोक्षसम्पादनार्थं यत्नः करणीयः एतावानेव यजतां यः निःश्रेयसोदयः तदेव उक्तं त्रैविद्यानां भागवतसङ्गतः यद्भागवतसङ्गतः भावः भगवती अचलः भावः यः वर्तते तादृशभावेन किं भवति निःश्रेयसस्य उदयः अर्थात् परमपुरुषार्थस्य मोक्षस्य उदयः लाभः भवति अन्यत् सर्वं तुच्छम् अर्थात् आरम्भे त्रैविध्यत्वं तेषां नाम बहुविधदेवानाम् आराधनं बहुविधफलार्थं कुर्वन्ति भवतु नाम तदनावश्यकम् इति न तत्सर्वं विधाय कृत्वा बहुजन्मानन्तरम् अस्माकं श्रीमद्भागवतश्रवणे आसक्तिः भविष्यति आसक्तिः जागर्ति आसक्तिः उदेति तेन भावेन अस्माकं मोक्षः भवति इति उच्यते ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रम् आत्मप्रसाद उभयत्र गुणेष्वसङ्गः कैवल्य संवृत पतस्त्वथ भक्तियोगः को निर्वृतो हरिकथासु रतिं न कुर्यात् एवं वदन्ति अत्र किमुच्यते इदानीं ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रं यदा हरिभक्तानां समागमः सङ्गः अस्माकं भवति तदानीं तस्मिन् सङ्गे अस्माभिः किं क्रियते हरिभक्तानां समागमः यदा भवति तदानीम् अस्माभिः किं करणीयं तस्मात् पुरुषात् अस्माभिः हरिकथा श्रवणीया श्रीमद्भागवतकथा अत्यन्तम् आदरेण श्रीमद्भागवतकथायाः श्रवणं कुर्यात् इति उच्यते तदनं किं भवति संसारसागरे त्रिगुणात्मक ऊर्मयः याः सन्ति तस्य प्रतिरोधार्थं यत् ज्ञानम् आवश्यकं तादृशज्ञानम् अस्माकं भागवतस्य श्रवणेन उत्पद्यते पद्मावती ज्ञातं वा अस्माकं संसारचक्रे
त्रिगुणात्मक ऊर्मयः प्रवाहाः बहवः उपलभ्यन्ते किल तेषां निरोधार्थं किञ्चित् ज्ञानम् आवश्यकम् तज्ज्ञानं कथम् उपलभ्यते श्रीमद्भागवतकथायाः श्रवणेन एवञ्च भागवतकथाश्रवणेन किञ्चित् ज्ञानम् उपलभ्यते तेनैव ज्ञानेन अस्माभिः याः ऊर्मयः समुत्पद्यन्ते त्रिगुणात्मिकाः याः ऊर्मयः संसारचक्रे उपलभ्यन्ते संसार अब्दौ समुद्रे अस्माकम् उपलभ्यन्ते तान् सर्वान् ताः नाशयितुम् एतज्ज्ञानम् अस्माकम् आवश्यकं भवति तेन किम् उपलभ्यते अनन्तरं तादृशज्ञानेन किं भवति इति चेत् अस्माकम् अन्तःकरणं परिशुद्धं भवति तेन ज्ञानेन अन्तःकरणं परिशुद्धं भवति अनन्तरं विलक्षणः कश्चन आनन्दः अस्माकं मनसि उदेति उत्पद्यते जायते अनन्तरं विषयपदार्थेषु यदाकर्षणं पूर्वमासीत् तदाकर्षणं विनश्यति पूर्वं किमभूत् विषयपदार्थेषु अस्माकम् अत्यन्तम् आकर्षणमासीत् तदाकर्षणं किं भवति निरुद्धं भवति कथम् अस्माकम् अन्तःकरणम् इदानीं शुद्धमस्ति अत एव शुद्धं कथं सञ्जातं ज्ञानेन ज्ञानं कथं सञ्जातं हरिभक्तानां समागमेन भागवतस्य श्रवणेन एवञ्च एतत् निश्चितम् इदानीम् अस्माकं किं निश्चितम् अस्माकम् अन्तःकरणं शुद्धं वा न वा इति वयमेव विचारयितुं वयमेव शक्ताः समर्थाः इदानीं कथं सामर्थ्यम् इति चेत् यदि अस्माकं विषयपदार्थेषु विशेषरूपेण यदि अभिरुचिः न भवति तर्हि अस्माकम् अन्तःकरणम् इदानीं शुद्धं वर्तते इति ज्ञायते यदि पुनः पुनः विषयपदार्थेषु एव अस्माकम् अभिरुचिः भवति तर्हि अन्तःकरणम् अस्माकं न शुद्धम् इति विभावनीयम् अस्माभिरेव तत्र परीक्षां दत्वा परीक्षां स्वीकृत्य अस्माभिरेव निश्चेतुं शक्यते अतः किमुच्यते अनन्तरं किं भवति विषयपदार्थेषु आकर्षणं नश्यति अनन्तरं पुनः विष्णुवैष्णवेषु अस्माकं भक्तिः पुनः पुनः जायते भक्त्या किं भवति भगवतः अनुग्रहः भवति भगवदनुग्रहेण किं भवति मोक्षसाधनीभूतं यदपरोक्षज्ञानम् आवश्यकं तदपरोक्षज्ञानम् अस्माकम् उपलभ्यते ओम तदधिगमे उत्तरपूर्वाघयोः अश्लेषविनाशौ तद्व्यपदेशात् इति ब्रह्मसूत्रम् तदधिगमे यदा ब्रह्म अपरोक्षज्ञानमस्माकं जायते तदानीं पुनः उत्तरपूर्वाघयोः अश्लेषविनाशौ तद्व्यपदेशात् इति संचितकर्मणां प्रारब्धकर्म विहाय अन्येषां समेषां कर्मणां नाशो भवति उत्तरत्र पुनः यत् कर्म अस्माभिराचर्यते तत्कर्मणा अस्माकं संसारसङ्गः न भवति अतः अपरोक्षज्ञानम् उत्पद्यते अतः अत्र भागवते भगवान् श्री वेदव्यासः एवं वदति स तु वदति यः कोऽपि तथा न करोति स तु महात्मा भगवान् वर्तते वेदव्यासः अतएव वदति सः वदति अतः कः निर्वृतः हरिकथासु करतिं न कुर्यात् एवञ्च भागवतश्रवणेन अस्माकम् एतादृशं महत् प्रयोजनम् उपलभ्यते किल
अतः श्रीमद्भागवतस्य श्रवणे कस्य वा मनः न प्रवर्तते इति प्रश्नं करोति। सर्वे इच्छन्ति, यतः हरिकथाश्रवणेन अस्माकं मोक्षाख्यपुरुषार्थः अन्तिमपुरुषार्थः अस्माकम् उपलभ्यते। अतएव सर्वेषां जनानां श्रीमद्भागवतश्रवणे आसक्तिर् अवश्यं भवत्येव। कस्य न जायते इति प्रश्नं करोति भगवान् वेदव्यासः। अस्माभिरेव इदानीम् उत्तरं दातव्यं भवति। किं सर्वेषाम् एतादृशज्ञानं भवति वा इति अस्माभिः विचारः करणीयो भवति। ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रम् आत्मप्रसाद उभयत्र गुणेष्वसङ्गः कैवल्यसंवृतपथः पतस्तु अथ भक्तियोगः को निर्वृतो हरिकथासुरतिं न कुर्यात् इति। हरये नमः। बहु उच्यते अत्र, अत्यन्तम् आश्चर्यम्। उक्तरूप भागवत संगस्य अचलभावजनकत्वं भक्तिजनकत्वं परंपरया इति दर्शयन् भागवत संग पदसूचितां भागवतानां संगः संपर्कः इत्यनेन किम् उपलभ्यते? हरिकथारतिं स्तौति। अर्थात् भागवतानां समागमेन अस्माकं किं प्रयोजनं? तेषां सेवां विधाय तत्सकाशात् अस्माभिः श्रीमद्भागवतकथा श्रोतव्या। यतः यः भागवतं सम्यक् जानाति तत्समीपं गत्वा अस्माभिः किं क्रीडां कुर्मः इति वा, अथवा आवौ मिलित्वा आवौ मेलनं भूत्वा सम्यक् भोजनं कुर्मः इति वक्तव्यं वा? नैव। यदा श्रीमद्भागवतं यः श्रीमद्भागवतं सम्यक् जानाति, भागवतं वक्तुं यः समर्थो वर्तते, तत्समीपं गत्वा अन्यत् सर्वं न प्रष्टव्यम्। भागवतकथा निरन्तरं श्रोतव्या। तेन किं भवति अस्माकं? तदेव उच्यते, यासु कथासु श्रुतासु सतीषु। अर्थात् यस्याः कथायाः निरन्तरं श्रवणेन अस्माकं मनसि भक्तिभावः सम्यक् भविष्यत्येव। सर्वतः प्रतिनिवृत्तम् उपरतं गुणोर्मिणां सत्त्वादिगुणाः एव ऊर्मयः तरङ्गाः तेषां चक्रं समूहः यस्मात् तत्। अर्थात् श्रीमद्भागवतकथायाः निरन्तरश्रवणेन किं कः लाभः, किं प्रयोजनम् इति चेत् अस्माकं मनसि किञ्चित् ज्ञानं तदानीम् उद्बुध्यते, ज्ञानम् उत्पद्यते। जागृतो भवति जागृतं भवति किञ्चित् विलक्षणं ज्ञानम्। तेन ज्ञानेन किं भवति? गुणोर्मिणां सत्वरगुण रजोगुण तमोगुणाः एव संसाराख्य समुद्र मध्ये विद्यमानाः ऊर्मयः, अर्थात् तरंगाः। तेषां तरंगाणां यः समूहः वर्तते, चक्रं वर्तते, तादृश समूहस्य प्रतिरोधं करोति एतद् ज्ञानम्। अतः भागवतानां समागमेन तस्मात् भागवत पुरुषात् या कथा अस्माभिः वारं वारं श्रूयते, या कथा अस्माभिः श्रुता भवति, तया कथया अस्माकं मनसि विलक्षणं किञ्चित् ज्ञानं समुदेति। तेन ज्ञानेन संसार समुद्रे त्रिगुणात्मिकाः अथवा त्रिगुणजन्याः याः ऊर्मयः ये तरंगाः वर्तन्ते, तेषां तरंगाणां यच्चक्रं समूहः निकरः
निवहः समुदायः वर्तते तस्य निवहस्य समुदायस्य कर्तनं भवति। अतः तादृशज्ञानस्य ज्ञानस्य तावती शक्तिर्वर्तते। अनन्तरं किं भवति? यदा अस्माकं त्रिगुणजन्यानां पदार्थानां त्रिगुणजन्यत्वात् अज्ञानादीनां नाशः ज्ञानेन भवति, तदानीं मनसि नैर्मल्यं संजायते, अंतःकरणं शुद्धं भवति। आत्मप्रसादः, आत्मप्रसाद इत्यस्य अयम् एतदेव। आत्मनः नाम मनसः प्रसादः, प्रसन्नता जायते। मनप्रसादानन्तरं किं भवति? उभयत्र इह परत्र स्वर्गादौ विद्यमानेषु विषयेषु अस्माकम् असंगः भवति। अर्थात् स्नेहराहित्यलक्षण वैराग्यम् उत्पद्यते अस्माकं तेषु विषयपदार्थेषु। केवलम् अत्र भूमौ विद्यमानेषु विषयपदार्थेषु विरागः इति न, किन्तु स्वर्गे यत् सुखं वर्तते तस्मिन् स्वर्गसुखे एवम् अत्र ये विषयाः उपलभ्यन्ते तेष्वपि अस्माकम् असङ्गः भवति। कुतः असङ्गः भवति? अस्माकम् अन्तःकरणम् इदानीं शुद्धं वर्तते। अन्तःकरणं कथं शुद्धं सञ्जातं? विलक्षण किञ्चित् ज्ञानेन, अर्थात् अज्ञानप्रतिरोधक ज्ञानेन एतादृश अन्तःकरणम् अस्माकं परिशुद्धं सञ्जातं। ज्ञानं कथं जायते? भागवतानां समागमात्। भागवतानां समागमात् कथं जायते? तैः भागवती कथा या वर्तते तस्याः कथायाः निरन्तरं श्रवणेन अस्माकं किञ्चित् ज्ञानं जायते। कथा कथं श्रुता अस्माभिः? भागवतानां समागमात्। भागवतानां समागमः कथं भवति अस्माकं? भागवतसङ्गः कथं भवति इति चेत्, भागवतसङ्गः अस्माकं त्रैविद्यानाम् अस्माकं बहुषु विषयपदार्थेषु पुनः पुनः सञ्चारं विधाय तत्र विद्यमानम् असारम् अनुभूय अनन्तरम् अस्माकं तत्र वैराग्यं जायते किञ्चित्। अतः भागवतानां सङ्गः भवति, कथा श्रूयते, अनन्तरम् अस्माकं किञ्चित् ज्ञानम् उदेति। तेन ज्ञानेन विषयपदार्थेषु इह विद्यमानेषु स्वर्गादिषु विद्यमानेषु विषयपदार्थेषु अस्माकं वैराग्यं भवति। एवञ्च भक्तिः उदेति, समुदेति, अंतःकरणं शुद्धं भवति। शुद्धे अंतःकरणे भगवद्ज्ञानं मोक्षसाधनीभूतं यज्ञानं वर्तते तादृशम् अपरोक्षज्ञानं जायते। तेन ज्ञानेन भगवतः श्रीहरेः श्रीकृष्णस्य अस्माकं प्रसादः भवति। तेन प्रसादेन अस्माकं मोक्षः उपलभ्यते इति उच्यते। अत एव इदानीं भगवान् श्री वेदव्यासः वदति, एवञ्च श्रीमद्भागवतकथायाः एतावत् बृहत् महत् विलक्षणं प्रयोजनं वर्तते। अत एव श्रीमद्भागवतकथायाः श्रवणे कः रतिं न कुर्यात्? बुद्धिमान् यः भवति तर्हि सः अवश्यम् एव श्रीमद्भागवतकथायाः श्रवणार्थं धावति, प्रतिधावति। तदेव उच्यते। को निर्वृतो हरिकथासु रतिं न कुर्यात्? निर्वृतः कः? तदेव उच्यते अत्र। निर्वृतः कः? निर्वृतः अर्थात् हरिकथा श्रवण सुखज्ञः,
हरिकथायाः श्रवणेन यद् विलक्षणं सुखं जायते तादृशसुखं यः जानाति सः निर्वृतः सुखज्ञानी। कः सुखज्ञानी? हरिकथासु न कुर्यात्। पुनः पुनः हरिकथायाः श्रवणे मनः प्रवर्तते तस्य। कः न करोति मनः प्रवृत्तिम् इति एव अत्र प्रश्नः क्रियते। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासिकीं ऋषिं कविम् इति उच्यते। एवञ्च एतत् सर्वम् उक्त्वा शौनक उवाच एतद्वर्तते वा? शौनकः इदानीं शुकाचार्यं प्रति पृष्टवान् परीक्षितः अन्यत् किं पप्रच्छ इति शौनकः सूतपुराणिकं प्रति इदानीं वदति। सूतपुराणिकस्य समीपे शौनकः एवं पृच्छते, एतत् सर्वम् अभूत्, अन्यत् परीक्षित् राजा वर्तते किल, सः राजा अन्यत् किं पृष्टवान् शुकाचार्यस्य समीपे, तत्सर्वमपि इदानीम् अहं श्रोतव्यं भवति। तत्सर्वं श्रोतुम् अहम् अत्यन्तम् उत्सुको अस्मि। मदीया इच्छा प्रवर्तते एवम्। अतः कृपया वदन्तु। यतः राजा सोऽपि सज्जनः, हरिकथायाः वक्ता शुकाचार्यस्तु सज्जनतमः वर्तते। एवञ्च यत्र उभयोः सज्जनयोः मेलनं भवति तत्र हरिकथायाः माहात्म्यस्य वर्णनमेव भवति। अतः अयं परीक्षित् सज्जनः वर्तते। बाल्ये एव यदा सः क्रीडन् आसीत् बाल्ये तदानीमपि अयं परीक्षित् भगवत्पूजात्मकं क्रीडा विशेषमेव कृतवान् वर्तते। अतः सर्वदा भगवन्निष्ठो वर्तते अयं राजा। शुकाचार्यस्तु सर्वदा आबाल्यात् शुकाचार्यः भगवन्निष्ठ एव वर्तते। एवञ्च एतेषां भागवतसङ्गतानाम् उभयोः मेलनेन इदानीं किं प्रवृत्तम्, कृपया तत्सर्वं वदतु इति इदानीं शौनकः सूतपुराणिकं प्रति पृच्छति। हरये नमः। श्रीकृष्णार्पणमस्तु। हरये नमः।